श्लोकः अथवा चतुर्थः। चतुर्थः। चतुर्थो वा? हरये नमः। तृतीयः प्रायः समाप्तः इति। अतः अतः कविर्नामसु यावदर्थः स्याद् अप्रमुक्तो व्यवसाय बुद्धिः सिद्धे अन्यथार्थे नयतेत तत् परिश्रमं तत्र सवीक्षमाणः। एतत् सर्वम् अत्यन्तम् इम्पोर्टेण्ट् भवति। एवं किमुच्यते इदानीम् इति चेत् अतः कविः नामसु यावदर्थः स्यात् अप्रमत्तः व्यवसाय बुद्धिः सिद्धे अन्यथार्थे नयतेत तत् परिश्रमो तत्र समीक्षमाः। अतः विवेकी यः वर्तते, अत्यन्तं विवेकवान् पुरुषः यः वर्तते, सः एवं न करोति इति वर्तते। अर्थात् इंद्रादीनाम् उपासनां विधाय मायामये वासनया शयानः परिभ्रमन् तत्र न विन्दते अर्थान् इति उक्तम्। यदि इंद्रादिदेवान् उपास्य यदि स्वर्गादिफलं याचते तर्हि पुनः पुनः संसारे एव सः निमग्नो भवति, सः मोक्षं न प्राप्नोति। अतः इंद्रादि नामभिः विष्णुरेव उपास्यः इत्युक्तम्। अतः यः ज्ञानी वर्तते, अतः कविः नामसु यावदर्थः स्यात्, अतः सर्वे शब्दाः भगवद्विषयकाः सन्ति। सर्वे शब्दाः जगति यावन्तः शब्दाः उपलभ्यन्ते ते सर्वेऽपि शब्दाः भगवद्वाचकाः इत्येव जानीयात् इति उच्यते। यः कोऽपि शब्दः भवेत्, हरिः, हरः, शिवः, स्कन्दः, पुस्तकं, घटः, पत्रं, पुष्पं, लता, वृक्षः, यः कोऽपि शब्दः भवेत्, सर्वैः शब्दैः भगवान् एव वाच्यो भवति इति ज्ञानी जानाति। सर्वेषां शब्दानां समन्वयः भगवती एव भवति इति सः चिन्तयति। अतः जीवन निर्वहणार्थम् अस्माकं यावन्तः शब्दाः आवश्यकाः भवन्ति तत्शब्दान् गृहीत्वा व्यवहर्तव्यम्। एकोऽपि शब्दः अधिकः न भवेत् इति उच्यते। इदानीं भोजनार्थं वयं गच्छामः, पत्नी वा अन्या वा अथवा अन्यः पुरुषो वा अस्माकं प्रति भोजनविषये परिवेषणं करोति। तदानीं अन्नम् आवश्यकम्, अन्नं परिवेशयतु इत्युक्त्वा आहा कथमस्ति, अन्नस्य सुगन्धः कथमस्ति, अत्यन्तं समीचीनं वर्तते, अन्नस्य यदि क्वथितम् अधिकं भवति चेत् अतीव माधुर्यम् इत्यादि व्यवहारं ज्ञानी न करोति। लोके तदेव उत्तरत्र उच्यते, सत्यां क्षितो किं कशुभु प्रयासैः बाहोपसिद्धेह्युपबर्हणैः किं सत्यञ्जलो किं पुरुपर्णपात्रैः दिग्वस्त्रलाभे सति किं दुकूलैः। अत्यन्तं ज्ञानिनां व्यवहारः एवं वर्तते। अत्यन्तं ज्ञानिनः इति ये सन्ति
सर्वत्र भगवान् वर्तते इति सर्वत्र भगवन्तं ये ज्ञानिनः पश्यन्ति तेषां व्यवहारः अन्यादृश एव भवति। यङ्कमपि शब्दं स्वार्थाय नैव ते उपयुज्यन्ते। यः कोऽपि शब्दः नैव उपयुज्यते तैः। यावदावश्यकता वर्तते तावानेव शब्दः तैः व्यवहर्तव्यो भवति। एवमेव व्यवहारः लोके अस्माभिः क्रियते किल, तथा शब्दव्यवहारमपि अन्यवस्तुषु शब्दव्यवहारमपि ते न कुर्वन्ति। यदि शब्दव्यवहारः भवति भगवन्तम् उद्दिश्य एव। यतः सर्वे शब्दाः भगवद्वाचकाः सन्ति। वेदैश्च सर्वैरहमेव वेद्यः। लौकिक वैदिक ध्वन्यात्मक वर्णात्मक अशेष शब्दार्थ ऋगादि सर्ववेदार्थ गायत्री अर्थ प्रणवादि अर्थ इति सर्वैः अपि शब्दैः भगवान् लौकिक वैदिक सर्वैरपि शब्दैः भगवान् एव वाच्यो वर्तते इति भगवती एव शब्दानां समन्वयं कुर्वन्ति, न पुनः स्वार्थाय स्वप्रयोजनम् उद्दिश्य शब्दप्रयोगं ज्ञानिनः कदापि न कुर्वन्ति इति उच्यते। ज्ञानिनाम् अयं व्यवहारः वर्तते इति। तदेव उच्यते। सत्यां क्षितौ किं कशिपोः प्रयासैः बाहू स्वसिद्धेह्युपबर्हणैः किं सत्यञ्जलौ किं पुरुपर्णपात्रैः दिग्वस्त्रलाभे सति किं दुकूलैः। तदेव उच्यते। इदानीं स्वतः सिद्धिप्रकारं दर्शयति। कशिपोः अर्थात् कशिपुः नाम संस्कृतभाषायां शय्या इत्यर्थः। हिरण्यकशिपुः आमामाम् हिरण्यकशिपुः नाम हिरण्मयी कशिपुः तस्य आसीत्। अर्थात् सुवर्णमया शय्यां स्वीकृतवान्, अतः तस्य हिरण्यकशिपुः इति व्यवहारः। कशिपूकृत्य यं शेते इति वादिराजानां प्रयोगः वर्तते। अतः कशिपोः शय्यायाः प्रयासैः सम्पादन आयासैः तदुच्यते। सत्यां क्षितौ किं कशिपो प्रयासैः इति उच्यते। प्रयासैः सम्पादन शय्यायाः सम्पादनार्थं रात्रौ निद्रा करणीया। अस्माभिः विचिन्त्यते शय्या आवश्यकी। एवमेव उपरि प्रदेशात् किं शय्या पतति वा? नैव पतति। अतः शय्यायाः विक्रयणं क्रयणं करणीयम्। शय्यार्थं किं धनम् आवश्यकं भवति। तद्धनस्य सम्पादनार्थं पुनः अन्यत् कर्म करणीयं भवति। एवञ्च ज्ञानिनः एवम् आलोचयन्ति। ओहो एवं वर्तते। एवञ्च धनसम्पादनार्थम् अन्यत्र गन्तव्यम्, अन्यत् कर्म करणीयं। तत्र बहूनां शब्दानां प्रयोगः अस्माभिः करणीयो भवति। भगवदितरत्र अस्मदर्थम् अस्मत्प्रयोजनाय भगवदितरत्र बहूनां शब्दानां प्रयोगः असाधुः। अतः हे कथम् अस्ति ज्ञानिनां व्यवहारः। उत्तमज्ञानिनः एवं चिन्तयन्ति। अतः किं कुर्वन्ति? शय्या मास्तु। शय्या कुतः? शय्यां विना तदेव उच्यते। शय्यां विना शेतुं शक्यते किल, निद्रातुं शक्यते किल इति उच्यते। शय्याभावे कुत्र अस्माकं निद्रा भवति, कुत्र निद्राति सः इति चेत् तदेव उक्तं। सत्यां क्षितौ किं कशिपो प्रयासैः
अर्थात प्रयासैः नाम संपादन आयासैः प्रयत्नैः प्रयत्नैः किं तादृश प्रयत्नैः किम् अनावश्यकम् कुत्र अस्माकं शयनं कुत्र भवति क्षितिः वर्तते भूमिः वर्तते विस्तृता भूमिः वर्तते यत्र कुत्रापि गच्छामः पाषाणम् उपलभ्यते हे पाषाणं प्रयच्छतु इति शब्दव्यवहारः तत्र नैव अपेक्षितः वर्तते विस्तृता भूमिः वर्तते काननेषु वर्तते गिरिकन्दरेषु वर्तते तत्र गत्वा शयनं करणीयम् एवञ्च स्वापार्थं शय्यायाः आवश्यकता नास्ति यदि आवश्यकता भवति तर्हि ए भो महात्मा महात्मन् मां प्रति शय्यां ददातु इति याचना करणीया अथवा शय्यायाः सम्पादनार्थं धनसम्पादनं करणीयं धनमावश्यकं भवति धनार्थम् अन्यत्र गत्वा कर्म करणीयं भवति एतत् सर्वं मास्तु भूमौ एव वयम् अत्यन्तं सुखेन वयं शयामः इति विचिन्त्य ते शब्दव्यवहारं शय्यार्थं शब्दव्यवहारमपि ते न कुर्वन्ति प्रयत्नमपि न कुर्वन्ति यदि यत्नः क्रियते प्रयत्नः क्रियते भगवदाराधनार्थमेव अन्यत्र यदि यत्नः क्रियते स तु यत्नः व्यर्थः इति चिन्तयन्ति ज्ञातं वा त्रिविक्रम आम् कथं वर्तते ज्ञानिनां व्यवहारः तदेव उच्यते सत्यां क्षितौ क्षितौ सत्यां सप्तमी विभक्तिः क्षितौ सत्यां कशिपोः प्रयासैः किं कशिपोः सम्पादनार्थं प्रयासैः अत्यन्तं प्रयत्नैः किं किम् आवश्यकम् अनन्तरं स्वसिद्धे हि स्वबाहौ बाहौ स्वसिद्धे हि उपबर्हणैः किम् उपबर्हणम् इति उच्यते उपबर्हणं नाम शिरःपीठं शिरःपीठं नाम पिल्लो शयनार्थं पिल्लो आवश्यकं सर्वैः उच्यते अस्माकं पिल्लो आवश्यकं यदि पिल्लो न भवति तर्हि शेतुमेव अस्माकम् अत्यन्तं कठिनं भवति इति वदन्ति अतः ज्ञानिनः वदन्ति बाहौ स्वसिद्धे स्वसिद्धे स्वतः अनायासेन बाहू भगवता दत्तौ वर्तेते बाहुः बाहू बाहवः अतः बाहौ इति वर्तते स्वसिद्धे बाहौ स्वसिद्धे सप्तमी विभक्तिः सचि सप्तमी अत्र प्रयुज्यते बाहौ स्वसिद्धे सति स्वयमेव बाहौ विद्यमाने सति बाहू विद्यमाने सति तदानीम् उपबर्हणैः किम् अतः यदि निद्रा भवति उपबर्हणम् आवश्यकं चेत् एवं कुर्मः एवञ्च बाहुः वर्तते किल एनं बाहुम् उपयुज्य उपबर्हणत्वेन एनं बाहुम् उपयुज्य एवमेव शिरःपीठं सम्पाद्य अस्माभिः शयनं कर्तुं शक्यते तदर्थम् ऐबो महाराजा महाराजा कृपया उपबर्हणं देहि इति शब्दप्रयोगः कुतः उपबर्हण सम्पादनार्थं प्रयत्नः कुतः मास्तु प्रयत्नः इति बाहो स्वसिद्धेहि उपबर्हणैः किम् अतः शिरःपीठैः किम् उत्शीर्षकैः इति यावत् उत्शीर्षकम् इत्यपि उच्यते उपबर्हणम् इत्यस्य उत्शीर्षकं शिरःपीठम् उत्शीर्षकैः किम् अनन्तरं सत्यञ्जलो किं पुरुपर्णपात्रैः इदानीं किमपि भक्षणार्थं पात्रस्य आवश्यकता नास्ति यतः भगवान् करद्वयं दत्तवान्
एवञ्च यदि करद्वयानां संयोगः क्रियते अंजलिः समुत्पद्यते। अंजलि मध्ये आहारं स्वीकृत्य आहारं निक्षिप्य एवमेव खादितुं शक्यते, एवमेव खादितुं शक्यते किल। अतः पात्रस्य आवश्यकता कुतः वर्तते? अतः पात्रमेव अनावश्यकम् इति ज्ञानिनाम् आशयः। सत्यञ्जलौ किं पुरुपर्णपात्रैः पत्रैः कृतं पात्रम् अनावश्यकम्। अतः तेषां पात्राणां सम्पादनार्थम् अस्माकं प्रयत्नोऽपि अनावश्यकः। अंजलिः वर्तते, अंजलौ सिद्धे सति पुरुपर्णपात्रैः किम् इति विचारयन्ति। अनन्तरं प्रतिदिनम् एकैकं वस्त्रम् अस्माभिः ध्रियते किल, परन्तु ते विचिन्तयन्ति दिग्वस्त्रलाभे सति किं दुकूलैः। दुकूलस्य आवश्यकता कुतः वर्तते? दिगेव वस्त्रं, दिशः सन्ति किल, पूर्वा प्रतीचि उदीचि अवाचि इति दिशः सन्ति किल। दिशः एव वस्त्राणि भवन्ति। अर्थात् दिगंबराः भवामः वयम्। अंबरस्य वस्त्रस्य आवश्यकता कुतः वर्तते? यदि वस्त्रम् आवश्यकं भवति तर्हि तदर्थं यत्नः करणीयः, धनम् आवश्यकं भवति तदर्थम् अन्यत्र कर्म, शब्दानां प्रयोगः करणीयः। तन्मास्तु दिग्वस्त्रलाभे सति किं दुकूलैः। दिगेव वस्त्रं दिग्वस्त्रम्। अतः दिग्वस्त्रलाभे सति दिग्रूपाणां वस्त्राणां लाभे सति अर्थात् दिगंबरता रूपान् नग्नतायां सत्यां, दिगंबरत्वं नाम किं? नग्नता। नग्नतायां सत्यां दुकूलैः किं क्षौमादिवसनैः किं प्रयोजनम्? मास्तु, वस्त्रमेव मास्तु। एवमेव प्राणिनः सन्ति। इदानीं गौः वर्तते, किं गौः वस्त्रं गौः धारयति? अश्वः वर्तते। एवमेव अस्माकं वस्त्रस्य आवश्यकता कुतः इति ज्ञानिनः विचिन्त्य वस्त्रमपि न स्वीकुर्वन्ति। सत्यां क्षितौ किं कशिपोप्रयासैः बाहौ स्वसिद्धेह्युपबर्हणैः किं सत्यञ्जलौ किं पुरुपर्णपात्रैः दिग्वस्त्रलाभे सति किं दुकूलैः इति अत्यन्तं ज्ञानिनः सर्वत्र भगवन्तं ये पश्यन्ति तेषां व्यवहारः एवं भवति इति उच्यते। अनन्तरं ततोपि किञ्चित् न्यूनाः ज्ञानिनः वर्तन्ते, तेषां व्यवहारः कथं भवति इति उच्यते इदानीं। अतः अनन्तरं पुनः एतदुच्यते, ननु भवादृशानां योगिनां पुनः शरीरयात्रा सिद्धावपि अपरिपक्वयोगिनः सन्ति किल। अपरिपक्वयोगिनां पुंसां कथम् उपभोगः सम्पत्स्यते इति चेत् तदुच्यते। चीराणि किं पति न सन्ति दिशन्ति भिक्षां नो वाङ्ग्रिपः परभृतः सरितोऽप्यशुष्यन् वृद्धा गुहा किम् अवधूत सुहृन्न कृष्णः कस्मात् भजन्ति कवयो धन दुर्मदान्धान्। केचन परिपक्वयोगिनः एते न, ये परिपक्वयोगिनः वर्तन्ते अर्थात् सर्वत्र भगवन्तं द्रष्टुं ये समर्थाः सन्ति तेषां व्यवहारः आरम्भे यथा उक्तं तथा। इदानीं एते परिपक्वयोगिनः न, अपरिपक्वयोगिनः। एतेषां व्यवहारः कथं भवति इति चेत्
चीराणि किं पति न सन्ति दिशन्ति भिक्षां परिपक्वयोगिनां स्वतः सिद्धिप्रकारम् उक्त्वा इदानीम् अपरिपक्वयोगिनां प्रथम आह पटचीराणि गृहिभिः देयानि गृहिणः सन्ति किल पटि चीराणि चीराणि किं पति न सन्ति इति उच्यन्ते दिशन्ति भिक्षां नो वा अङ्घ्रिपाः पटचीराणि सन्ति गृहिभिः देयानि चीराणि पटचीराणि पथि मार्गे दरिद्राणां च भिक्षूणाम् आच्छादनकरणानि च दरिद्राणां च भिक्षूणाम् आच्छादनार्थम् अतः शरीरस्य एते अपरिपक्वयोगिनः एते नैव दिगम्बराः एते नैव अवधूताः नग्नतां नैव स्वीकृतवन्तः एते वस्त्रं ध्रियन्ते एतैः वस्त्रं ध्रियते परन्तु अन्यत्र गत्वा वस्त्रार्थं याचनां नैव कुर्वन्ति याञ्छा नास्ति याचना नास्ति किं कुर्वन्ति चीराणि किं पति न सन्ति इति उच्यते अतः चीराणि वर्तन्ते किल पटचीराणि वर्तन्ते किल चीराणि इत्यस्य चीर्णानि चीराणि गृहस्थाः सन्ति गृहस्थैः नूतनं वस्त्रं ध्रियते अनन्तरं यत् प्राचीनं वस्त्रं वर्तते जीर्णं वस्त्रं वर्तते तद्वस्त्रं किं कुर्वन्ति बहिः ते निक्षिपन्ति बहिः ते प्रक्षिपन्ति तानि वस्त्राणि कुत्र उपलभ्यन्ते मार्गेषु तत्र तत्र उपलभ्यन्ते अतः तद्वस्त्रमेव स्वीकृत्य अस्माकं धारणार्थं तद्वस्त्रमेव वर्तते किल अतः अन्यत्र गत्वा वस्त्रार्थं याचना नैव करणीया इति उच्यते एतैः वस्त्रम् उपयुज्यते परन्तु वस्त्रार्थं विशेषरूपेण प्रयत्नः न क्रियते मार्गमध्ये ये यानि वस्त्राणि उपलभ्यन्ते जीर्णानि चीर्णानि वस्त्राणि यानि उपलभ्यन्ते तानि वस्त्राणि स्वीकृत्य ते कालस्य यापनं कुर्वन्ति तावदेव तदेव तद्धृत्वा ते अन्यत्र अटन्ति चीराणि किं पति न सन्ति अनन्तरं दिशन्ति भिक्षां नो वा अङ्घ्रिपाः इति उच्यते अनन्तरं किम् अनन्तरं नन्मेवं वस्त्राणाम् अन्यथा सिद्ध्या तदर्थं यत्नः नैव क्रियते यत्नाभावेपि अन्नार्थम् उदकार्थं जलार्थं वा स्वस्थानार्थम् अर्थात् वासार्थं वा यत्नः आवश्यकः किल इति चेत् तत्रापि विशेषयत्नः नैव आचर्यते कथं तेषामपि अन्यथा सिद्धिं क्रमेण अत्र उच्यते दिशन्ति भिक्षाम् इत्यादिनः अङ्घ्रिपाः इत्यस्य अर्थः कः वृक्षाः अङ्घ्रिभिः पिबन्ति इति अङ्घ्रिपाः जलं पिबन्ति किल वृक्षाः कथं पिबन्ति अङ्घ्रिभिः पादैः अतः पादपः इति उच्यते पादैः पिबन्ति इति जलं पिबन्ति इति पादपाः वृक्षाः इत्यर्थः तदेव अङ्घ्रिपाः एवञ्च अङ्घ्रिपाः भिक्षां न दिशन्ति इति पृच्छते अर्थात् वृक्षेषु यथेष्टं फलादिकम् उपलभ्यते
तत्फलं स्वीकृत्य भोक्तुं शक्यते, तत्फलमेव खादन्ति। अतः भिक्षार्थम् अन्यत्र गृहीणां गृहं गत्वा तत्र याचनां नैव कुर्वन्ति। बहवः वृक्षाः सन्ति, विविधानि च फलानि उपलभ्यन्ते, अतः तत्फलं स्वीकृत्य यथेष्टम् उदरपोषणं कुर्वन्ति। तत्रापि विशेषयत्नः तैः न क्रियते। पानार्थं परवृतः सरितोऽपि किम् अशिष्यन् इति उच्यते। परवृतः इत्यस्य परान् बिभ्रति फलादिभिः पुष्णन्ति ते परवृतः वा अङ्घ्रिपाः, तत्रापि अन्वयः। एवञ्च परवृतः परान् बिभ्रति फलादिभिः पुष्णन्ति इति परवृतः वृक्षाः। वृक्षाः भिक्षां नोदिशन्ति, भिक्षां ते नैव दिशन्ति इति अत्र उच्यते। सरितोऽप्यशुष्यन्, जलम् आवश्यकं चेत् नदीं प्रति गच्छामः, यथेष्टं जलं नद्याम् उपलभ्यते, अथवा कूपं प्रति गच्छामः, तटाकं प्रति गच्छामः, तत्र अस्माकम् उपलभ्यते जलम्। एवञ्च जलार्थमपि विशेषयत्नः नैव क्रियते इति तैरुच्यते। एवञ्च इदं हेतुगर्भविशेषणं। परवृतः अङ्घ्रिपाः इति हेतुगर्भविशेषणं। सरितोऽप्यशुष्यन्, किं सरितोऽप्यशुष्यन्, किं सर्वत्र नद्यः किम् अशुष्यन्, शोषताङ्गताः वा नैव, यथेष्टं जलं ते दापयन्ति। अपिशब्दौ किम् इत्यनुकर्षणार्थे, तथा च भिक्षा फलादिरूपम् अन्नं किं नो दिशन्ति, दिशन्त्येव इत्यर्थः। अनन्तरं सरितः नद्यः अशुष्यन् किं, नाशुष्यन्, अद्यापि नद्यः प्रवहन्ति। अनन्तरं वासार्थं कुत्र, गृहम् आवश्यकं किल इति चेत् नैव गृहम् आवश्यकं। गुहाः, गिरिधर्यः, रुद्धाः, पिहिताः किं, यथेष्टं काननेषु गुहाः सन्ति, गिरिधर्यः वर्तन्ते, तत्र गत्वा वासं कर्तुं शक्यते इति उच्यते। गुहासु नैव, यदि गुहायां वयं स्मः भवामः तर्हि यदि सिंहः आगच्छति अथवा व्याघ्रः आगच्छति, अस्मान् खादति किल सिंहः व्याघ्रः, अतः गृहम् आवश्यकं भवति इति यदि उच्यते तर्हि तदुच्यते किम्, अवधूतानां धूलिधूसराङ्गानां योगिनां सुहृन् कृष्णः किं सुहृन्न, कृष्णः नास्ति वा अस्माकं रक्षणार्थं। यदि व्याघ्रः आगच्छति अस्मान् खादितुम्, अथवा सिंहः यदि अस्मान् चरितुम् अत्तुं यद्यागच्छति, तर्हि भगवान् श्रीकृष्णः वर्तते, स एव अस्मान् रक्षति। गर्भे शिशुं कः रक्षति, भगवान् एव रक्षति किल गर्भस्थ शिशुम्। अतः भागवते सप्तमस्कन्देपि प्रह्लादराजैः तदेव उक्तम्। अतः पतिस्थितं तिष्ठति दिष्टरक्षितं, गृहे स्थितं तद्विहतं विनश्यति। पतिस्थितं तिष्ठति दिष्टरक्षितं, यदि अस्माकं वस्तु कदाचित् पति च्युतं भवति, कुत्र वर्तते इति सर्वत्र अटनं कुर्मः, गवेषणं कुर्मः तद् वस्तु कृते। अनन्तरं
यत्र कुत्रापि भूमौ एव अस्माकं तदेव वस्तु यत्र अस्माभिः निक्षिप्तम् अथवा यत्र अस्माकं वस्तु च्युतम् आसीत् तद्वस्तु तत्रैव अस्माकम् उपलभ्यते। कुतः? दिष्टरक्षितं भगवता रक्षितं वर्तते तत्। भगवान् तद् रक्षणं करोति। यः कोऽपि आगत्य तद्वस्तु नैव स्वीकरोति तदानीं कुतः? भगवान् रक्षणं करोति। पतिस्थितं तिष्ठति दिष्टरक्षितम्। अतः मार्गमध्ये यदि स्थितं भवति च्युतं भवति अस्माकं वस्तु भगवदनुग्रहः वर्तते चेत् भगवानेव अस्माकं कृते पुनः लाभार्थं तद्वस्तु स एव रक्षति। गृहे स्थितं तद्विहतं विनश्यति। अस्माभिः गृहं प्रति एकं वस्तु आनीय अत्यन्तं रहस्येन अत्यन्तं जागरूकाः सन्तः वयं एकस्मिन् प्रदेशे यदि तद्वस्तु स्थापयामः कदाचित् तद्वस्तु नश्यति। चोरैः अपहृतं भवति तद्वस्तु। कुतः? गृहे स्थितं तद्विहतं विनश्यति। भगवदिच्छा नास्ति। यदि भगवदिच्छा न भवति एतद्वस्तु यत्र वर्तते तत्तथैव तत्रैव वर्तेत इति यदि भगवदिच्छा भवति तर्हि तथैव तिष्ठति। बहवः चोराः यद्यागमिष्यन्ति तथापि तत्रैव तदेव भवति। परन्तु यदि भगवदिच्छा न भवति तर्हि अत्यन्तं यत्नेन अस्माभिः रक्षितमपि तद्वस्तु भगवदिच्छा यदि न भवति भगवता रक्षितं यदि न भवति तर्हि तद् विनश्यति, नष्टं भवति इति सप्तमस्कन्धेऽपि एतद् उक्तम्। अतः गुहायां यदि वासं कुर्मः सिंहः आगत्य अस्मान् खादति किल इति प्रश्नः न भवेत्। यतः यदा अस्माकं गुहायां स्थितिर्भवति सिंहः व्याघ्रो वा आगत्य अस्मान् नैव खादति। कुतः? श्रीकृष्णः अस्मान् रक्षति। तदेव उच्यते वृद्धा गुहा किम् अवधूत सुहृन्न कृष्णः। अवधूतानां सुहृत् कः? श्रीकृष्णः एव। अतः श्रीकृष्णः एव अस्माकं रक्षको वर्तते इति भावनया यदि वयं गुहाम् आश्रित्य जीवामः तर्हि सर्वदा भगवान् एव अस्माकं रक्षणं करोति इति अत्र उच्यते। तस्मात् भजन्ति कवयो धनधुर्मदान्दान्। अतः कवयः अपरिपक्वयोगिनोऽपि कस्मात् धनधुर्मदान्दान् धनैः दुर्मदः तेन अन्धीभूताः जनाः वर्तन्ते, गर्विष्ठाः वर्तन्ते जनाः। तेषां समीपं गत्वा द्रव्यं न याचन्ते। याचनां कदापि नैव कुर्वन्ति। तदेव उच्यते कवयः धनदुर्मदान्धान् कस्मात् भजन्ति। अतः कस्मात् कदापि नैव भजन्ति इति उच्यते। कस्मात् भजन्ति धनदुर्मदान्धान्। अतः एवं अपरिपक्वयोगिनां व्यवहारो वर्तते इति शुकाचार्यः परीक्षितराजं प्रति एवं वदति। हरये नमः। चिराणि किं पति न सन्ति दिशन्ति भिक्षां नो वाङ्घ्रिपाः परवृतः सरितोऽप्यशुष्यन्। वृद्धा गुहा किम् अवधूत सुहृन्न कृष्णः कस्मात् भजन्ति कवयो धनदुर्मदान्धान्। सत्यां क्षितौ किं कचुः प्रयासैः बाहौ स्वसिद्धे ह्युपबर्हणैः किम्
सत्यञ्जलौ किं पुरुपर्णपात्रैः दिग्वस्त्रलाभे सति किं दुकूलैः। हरये नमः। हरये नमः। धन्यवादः।